जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे श्रीकृष्णा गोदावरीमध्यप्रदेशे स्वामिसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवातिषड्ढिसंवत्सराणां मध्ये स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ अधिकज्येष्ठमासे शुक्लपक्षे पञ्चम्यां वासरः वासरस्तु अद्य भौममातुर्युक्तायां शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अकार उकारमकार स्वरूपस्य लक्ष्मीनारायणस्वामी देवता अनुग्रह प्रीत्यर्थं यजमानस्य गोत्रोद्भवस्य चरकुरूलगोत्रोद्भवस्यायाहं वेङ्कटनारायणकोनण्टिनामधैष्यायां धर्मपत्न्याः निशा वेङ्कटनामधैष्यायां कोनण्टिनामधैष्यायां काशी वेङ्कटनामधैष्यायां सिद्धार्थवेङ्कटनामधैष्यायां नक्यनारायणम्मानाम्याः एतेषां सम्पूर्णसमस्तसा कुटुम्बानां क्षेमस्थैर्यविजयवीर्य अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं कुलिबाब्जीनाम्या सकुटुम्बश्चाद्दर्दबडिबलोश्च चिरञ्जीविनाम्याद्दर्दबडिबलगोत्रोश्च भुवन् कल्याणाम्या सकुटुम्बश्च सपरिवारश्च च పైకి వచ్చేయండి సార్, సమయం అవుతుంది వచ్చేయండి. చిరంజీవి గారు ఆటోమేటిక్ ఎన్నిక జరగమని చెప్తాడు, ముందే జరిగితే మనం బాగుంటుంది. ఓకే, ఇంకా జరిగింది కండువులు జరిపి ఇంకెన్ని జరపను. మీరు వచ్చేది షార్ట్ టైం చాలా పెద్ద టైం. వెంకటేశ్వర ఆరాధన. नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्. ಬರಲಿ ಎಲ್ಲ ಮಾಡ್ಬೋದಾ? ಅರ್ಚನೆ ತಾನೆ? ಹಾಂ ಸರಿ.